अथ श्री विष्णुपञ्जरस्तोत्रम्। ॐ अस्य श्री विष्णुपञ्जरस्तोत्रमन्त्रस्य नारद ऋषिः अनुष्टुप् छन्दः। श्रीविष्णुः परमात्मा देवता। अहं बीजं सोऽहं शक्तिः। ॐ ह्रीं कीलकम् मम सर्वदेहरक्षणार्थं पाठे विनियोगः। अथ ध्यानम्। परमं परस्मात् प्रकृतेरनादि मेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम्। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनम् त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां। पादौ रक्षतु गोविन्दौ जङ्घे चैव त्रिविक्रमः उरु मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः बाहुवै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षेत् ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशां श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत् पूर्वश्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वरः जले रक्षतु वाराः स्थले रक्षतु वामनः अट्टव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं
धनार्थे लभते धनं, विद्यार्थे लभते विद्यां, मोक्षार्थे लभते गतिम्। आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा, यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम्। मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेयशतस्य च, अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेदस्य पठनान्नात्र संशयः। जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके, ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम्, उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनम्, त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदिताम्। तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम्। पादौ रक्षतु गोविन्दौ जङ्घे चैव त्रिविक्रमः, उरुमे केशवः पातु कटिं चैव जनार्दनः, नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः, उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः, वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः, बाहुवै वासुदेवश्च हृदि दामोदरस्तथा, कण्ठं रक्षतु वाराः कृष्णश्च मुखमण्डलम्, माधवः कर्णमूले तु ऋषिकेशश्च नासिके, नेत्रे नारायणो रक्षेल् ललाटं गरुडध्वजः, कपोलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशाम्, श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत्, पूर्वश्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा, दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु, पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः, गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः, आकाशे च गदा पातु पाताले च सुदर्शनम्, सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः, विष्णुपञ्जरविष्टोऽहं विचरामि महीतले, राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे, नदीषु च रणे चैव चोरव्याघ्रभयेषु च, डाकिनी प्रेतभूतेषु भयं तस्य न जायते, रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर, रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वरः, जले रक्षतु वाराः स्थले रक्षतु वामनः, अट्टव्यां नारसिंहश्च सर्वतः पातु केशवः, दिवा रक्षतु मां सूर्यो रात्रो रक्षतु चन्द्रमः, पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः, रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः, स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः, मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः, अपुत्रो लभते पुत्रं धनार्थे लभते धनं, विद्यार्थे लभते विद्यां
मोक्षार्थे लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनम् त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम् पादौ रक्षतु गोविन्दौ जङ्घे चैव त्रिविक्रमः उरुमे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः बाहुवै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षेल्ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशां श्रीवत्साङ्कश्च सर्वेषामङ्गानां रक्षको भवेत् पूर्वश्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वरः जले रक्षतु वाराः स्थले रक्षतु वामनः अट्टव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रो रक्षतु चन्द्रमः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं
विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेदस्य पठनान्नात्र संशयः। जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्।